ॐ अङ्गं हरे पुलकितमाश्रयन्ती भृङ्गाङ्गनैव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। आमिलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकनिमेषमनङ्गतन्त्रम् आकेकरस्थितमनीनिकपक्ष्मनेत्रम् भूत्ये भवेन्मम भुजङ्गशयाङ्गनायाः। बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तडिन्दनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मय्यापतेत्ततिहमन्तरमीक्षणार्धम् मन्दालसं च मकरालयकन्यकायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। इष्टाविशिष्टमतयोऽपि यया दयार्द्र दृष्ट्या द्रविष्टपदं सुलभं लभन्ते दृष्टिः प्रव्यष्टकमलोदरदीप्तिरीष्टाम् पुष्टिं कृषिष्ट मम पुष्करविष्टरायाः। दद्यादयानुपविनोद्रविणाम्बुधाराम् अस्मिन्न किंश्चन विहङ्गशिशो विषण्णे दुष्कर्म घर्ममपनीय चिरायुदूरम् नारायणप्रणयिनि नयनाम्बुवाहाः। गिर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालीकनभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शारङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी। त्वद्वन्दनानि दुरितोद्धरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसेः त्वां मुरारीहृदयेश्वरीं भजे। सरसजनिलये सरोजहस्ते धवलतमाङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्हस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनि विमलचारुजलप्लुताङ्गिं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीम् अमृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरिङ्गतैरपाङ्गैः अवलोकय मां किंश्चनानां प्रथमं पात्रं कृत्रिमं दयायाः। देवी प्रसीद जगदीश्वरि लोकमातः कल्याणगात्रिकमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः। स्तुवन्ति ये स्तुतिभिरमीभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकां गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुध भाविताशयायाः। इति श्रीमच्छङ्कराचार्यकृतं श्री कनकधारास्तोत्रं सम्पूर्णम्। श्री सद्गुरुचरणार्पणमस्तु।